अथ गणपत्यथर्वशीर्ष प्रारंभ. श्री गणेशाय नमः. ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गे स्तुष्टुवांसस्तनूभिः विषेम देवहितं यदायुः. ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु. ओम शांति शांति शांति. ओम नमस्ते गणपतये. त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि. त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतं मामम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं त्वत्तो जायते सर्वजगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणात्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहात्रयातीतः त्वं कालात्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्येयान्ति नित्यं. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरं. गणादिपूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एततव मनुस्वरूपं. गकारः पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वारशान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम्. ॐ सहिता सन्धिः सैषा गणेशविद्या गणकृषिः निचृद्गायत्री छन्दः गणपतिर्देवता. ॐ गं गणपते नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तचतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं च हस्तार्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृत्या पुरुषात् परम्. एवं ध्येयान्ति यो नित्यं स योगी योगिनान्वरः. नमो व्रातप्रतये नमो गणपतये नमः प्रथमपतये नमस्ते सुलम्बोदराय कदन्ताय विघ्ननाशने शिवसुताय श्रीवरदमूर्तये नमो नमः. एतदर्वशीषं योदिते स ब्रह्मभुवाय कल्पते स सर्वथा सुखमेधते स सर्वविघ्नरेण्यबाध्यते
स पञ्चमहापापात् प्रमुच्यते। सायं धियानो दिवसं कृतं पापं नाशयति, प्रातर्धियानो रात्रिं कृतं पापं नाशयति। सर्वत्राधियानोपविघ्नो भवति, धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षं शिष्याय न देयं, यो यदि मोहादास्यति स पापीयान् भवति। सहस्रवर्तनात् यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिं भिषिञ्जति स वाग्मी भवति। चतुर्थ्या मनस्न न जपति स विद्यावान् भवति। इत्यत्वरन् वाक्यं ब्रह्माद्यावरन् विद्यात् न बिभेति कदाचनेति। यो दुर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशवान् भवति, स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलं वाप्नोति। यः साध्यसामिद्भिर्यजति स सर्वं लभते, स सर्वं लभते। अष्टो ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्या प्रतिमासन्निधो वा जप्त्वा सिद्धमन्त्रे भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते। स सर्वविद् भवति, स भवति, स भवति। य एवं वेद इत्युपनिषद्। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गे सुष्ठुवांसस्तनूभिः विषम देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति न बृहस्पतिर्दधातु। ददातु। ॐ शान्ति शान्ति शान्तिः। इति श्रीगणपत्यर्थर्वशीर्षं समाप्तम्।